निरतिशय दीप्तियुक्तं ज्योतिषशब्दाभिधेयम्। ज्योतिषशब्दस्य निरतिशय दीप्तियुक्तं ज्योतिः अर्थः इत्युक्तम्। निरतिशय दीप्तियुक्त दिव्यमंगल विग्रह विशिष्टः इति पूर्वाधिकरणे उक्तम्। निरतिशय दीप्तियुक्तं ज्योतिषशब्दाभिधेयं प्रसिद्धवन् निर्दिष्टम्। अथ यतः परो दिवो ज्योतिः इत्यत्र प्रसिद्धवन् निर्देशः वर्तते। यतः परः दिवो ज्योतिः इति प्रसिद्धवन् निर्दिष्टम् ज्योतिषशब्दाभिधेयं निरतिशय दीप्तियुक्तम् इत्यनेन दिव्यमंगल विग्रह विशिष्टः परमपुरुषः अत्र विवक्षितः। तादृश परमपुरुषः एव ज्योतिषशब्दाभिधेयं प्रसिद्धवन् निर्दिष्टम् इति भाष्येण उच्यते। इदानीं कारणत्वव्याप्तः अमृतत्वप्राप्त्युपायत्वम् इति धर्मः। अथवा कारणत्वव्याप्तः अमृतत्वप्राप्त्युपायतया उपास्यत्वरूपधर्मः। अमृतत्वप्राप्त्युपायतया उपास्यत्वरूपधर्मः कारणत्वव्याप्तधर्मः। कारणत्वव्याप्तं यत् अमृतत्वप्राप्त्युपायत्वं तदुपास्यतया श्रुतः इन्द्रप्राणादिशब्दाभिधेयोऽपि परमात्मा एव इत्युच्यते। कारणत्वव्याप्तत्वम् अमृतत्वप्राप्त्युपायत्वे अन्वयते। उपायतया उपास्यत्वे कथनं तावत् अयुक्तमितः तथा सति असमर्थसमासः भविष्यति। प्राणस्तथानुगमादिति सूत्रम् कौशीतकी ब्राह्मणे प्रतर्दनविद्यायां प्रतर्दनो हवि दैवो दासीः इन्द्रस्य प्रियं धाम उपजगाम युद्धेन च पौरुषेण च इति कथितं वर्तते। तत्र प्राणस्तथानुगमादिति प्रथमसूत्रं कौशिकी ब्राह्मणे प्रतर्दनविद्यायाम् एवं वर्तते। प्रतर्दनो हवि दैवो दासी इन्द्रस्य प्रियं धाम उपजगाम युद्धेन च पौरुषेण च इति। प्रतर्दनः इति दैवोदासी दिवोदासपुत्रः इन्द्रस्य प्रियं धाम उपजगाम युद्धेन च पौरुषेण च इत्यस्ति। तत्र अस्य युद्धेन अस्य पौरुषेण च प्रीतः इन्द्रः तस्य धाम अयं गतवान्। तत्र वरं वृणीष्व इति इन्द्रः उक्तवान्। त्वमेव मे वरं वृणीष्व इयं त्वं
मनुष्याय हिततमं मन्यसे इति अनेन उत्तरं दत्तं। हे इंद्र, त्वमेव मे वरं मे मदर्थं वरं वृणीष्व। यं वरं हिततमं मन्यसे इत्युक्तवान्। त्वमेव मे वरं वृणीष्व यं त्वं मनुष्याय हिततमं मन्यसे इति पृथग्जनेन उक्तम्। इदानीं पृथग्जनेन उक्ते सः इन्द्रः उक्तवान् प्राणोऽस्मि प्रज्ञात्मा, अहं प्राणः अस्मि प्रज्ञात्मा भवामि, तं माम् आयुः अमृतम् इति उपासव। अहं प्राणः अस्मि प्रज्ञात्मा, तं तादृशं माम् आयुः अमृतम् इत्युपासत। इति तत्र उक्तवान्। तत्र प्रश्नः, हिततमं यदु उपासनं, यं त्वं मनुष्याय हिततमं मन्यसे इति तेन उक्तम्। अनेन किम् उक्तम्? उपास्व इति उक्तम् इन्द्रेण। तर्हि हिततमं यदुपासनं तस्य उपासनस्य कर्मतया, हिततम उपासना कर्मतया, हिततम उपासना कर्मतया इन्द्रप्राणशब्द निर्दिष्टः। इन्द्रः उक्तः, प्राणोऽस्मि इति तेनैव उक्तमस्ति। इन्द्रस्य प्रियन्धाम उपजगाम इत्यत्र इन्द्रशब्दः उक्तः। प्राणोऽस्मि इति तेनैव उक्तमस्ति। इन्द्रप्राणशब्द निर्दिष्टः जीव एव उत तदरिक्तः परमात्मा इति संशयः। अत्र प्राणशब्दस्य परमात्मत्वे विचार्यम्, इन्द्रशब्दस्य विचारविषयत्वम् आर्थम्। कुतः सूत्रे प्राणशब्दः एव वर्तते। किं युक्तं जीव एवेति, कुतः इन्द्रशब्दस्य जीवविशेष एव प्रसिद्धे। इन्द्रशब्दः जीवविशेष एव प्रसिद्धः। तत्समानाधिकरणस्य प्राणशब्दस्यापि तत्रैव वृत्ते। इन्द्रशब्दः जीवविशेष प्रसिद्धः, तत्समानाधिकरणः प्राणशब्दोऽपि तत्रैव वर्तते। तत्समानाधिकरणः नाम इन्द्रशब्दसमानाधिकरणतया प्रयुक्तः प्राणशब्दः इत्यर्थः। अयम् इन्द्राभिधानो जीवः पृथग्जनेन त्वमेव मे वरं वृणीष्व यं त्वं मनुष्याय हिततमं मन्यसे इत्युक्तः। अत्र इन्द्राभिधानः जीवः पृथग्जनेन त्वमेव मे वरं वृणीष्व यं त्वं मनुष्याय हिततमं मन्यसे इत्युक्तः। मामुपास्व इति स्वात्म उपासनं हिततमम् उपदिदेश। हिततमं पुष्टं, मामुपास्व इति स्वात्मनः यद् उपासनं तदेव हिततमम् इति उपदिष्टवान्। हिततमः कः भवति? अमृतत्वप्राप्त्युपायः। अमृतत्वप्राप्त्युपायः हिततमः। जगत्कारणस्यैव उपासनम् अमृतत्वप्राप्ति हेतुः। जगत्कारण उपासनमेव अमृतत्वप्राप्ति हेतुः। तस्य तावदेव चिरं यावन्नैमोक्ष्य अससम्पत्स्ये इति, तस्य तावदेव चिरं यावन्नैमोक्ष्य अससम्पत्स्ये इति जगत्कारणस्य उपासनमेव अमृतत्वप्राप्ति हेतुः इति लब्धम्। ज्ञातं वा? जगत्कारण उपासनमेव अमृतत्वप्राप्ति हेतुः इति। एवञ्च जगत्कारण उपासनमेव अमृतत्वप्राप्ति हेतुः। हिततममपि एव एवम्। इदानीम् अत्र कश्चित् प्रश्नः, तत्र किं जगत्कारणत्वं व्याप्तलिङ्गम् इति तत्र उक्तं किल।
जगत्कारणत्व व्याप्तलिंगम किं भवति अमृतत्व प्राप्ति उपायत्वं वा उपायतया उपास्यत्वं वा जगत्कारण उपासनस्यैव अमृतत्व प्राप्ति हेतुता इत्यस्ति अत्र तु जगत्कारण उपासनम् अमृतत्व प्राप्ति हेतुः इत्युच्यते तर्हि अमृतत्व प्राप्ति हेतुतया उपास्यत्वम् इत्यस्ति किल तदेव जगत्कारणत्व व्याप्तं लिङ्गं स्यात् किल एवं पश्यन्तु कारणत्व व्याप्त अमृतत्व प्राप्त्युपायतया उपास्यत्वेन इति पङ्क्तिरस्ति कारणत्व व्याप्तं किं भवति अमृतत्व प्राप्त्युपायत्वं वा अमृतत्व प्राप्त्युपायतया उपास्यत्वं वा कारणत्व व्याप्यम् अमृतत्व प्राप्त्युपायत्वं सुप्रकाशिकायां तु किमपि नास्ति कारणत्वाक्षेप लिङ्गभूयस्त्वं अस्ति भाष्ये कारणत्व व्याप्त अमृतत्व प्राप्त्युपायतया उपास्यत्वेन इत्यस्ति क्लेशः वर्तते किल कारणत्व व्याप्य धर्मः अमृतत्व प्राप्त्युपायत्वम् इत्युक्तौ अमृतत्व प्राप्त्युपायत्वं किन्निष्ठम् उपासननिष्ठं किल अमृतत्व प्राप्ति उपायत्वं तावत् ब्रह्मनिष्ठं नास्ति अमृतत्व प्राप्त्युपायत्वं वेदापि विशेषः ब्रह्मणि लङ्घितया उपादया उपास्यत्वमपि न भवति अमृतत्व प्राप्त्युपायत्वं ब्रह्मणि वर्तते परन्तु अत्र जगत्कारणोपासनस्यैव अमृतत्व प्राप्तिहेतुता इत्यस्ति तर्हि तु अत्र पश्यन्तु उचितमश्च अमृतत्व प्राप्त्युपाये एव इति भाष्यमुपरि पृष्ठात् जगत्कारणोपासनस्य अमृतत्व प्राप्तिहेतुता इति तदुपरि वर्तते तत्र श्रुतप्रकाशिकायां मुमुक्षुपास्यत्वं कारणत्वव्याप्तिम् इति लिखितं मुमुक्षुपास्यत्वस्य कारणत्वव्याप्तिं दर्शयति जगदिति इति मुमुक्षुपास्यत्वस्य कारणत्वव्याप्तिं दर्शयति जगदिति इति तत्र वर्तते तर्हि तु मुमुक्षुपास्यत्वं कारणत्वव्याप्तधर्मः इति वर्तते अमृतत्वप्राप्त्युपायतया उपास्यत्वं यत्र वर्तते वेदादि ब्रह्मनिष्ठः कश्चित् उपास्यत्वम् इति वा उपायत्वम् इति वा अस्मिन् अधिकरणे
जगत्कारणत्व व्याप्यधर्मः इत्यनेन गृहीतो धर्मः कः? गृहीतो धर्मः कः? मुमुक्षुपास्यत्वम् किन्तु सुखप्रकाशिकया लभ्यते। मुमुक्षुपास्यत्वेन अमृतत्वप्राप्ति हेतुतया उपास्यत्वम् जगत्कारणत्व व्याप्यधर्मः, परन्तु अमृतत्वप्राप्ति उपायतया उपास्यत्वम् इत्यत्र जगत्कारणत्व व्याप्त इत्यस्य अन्वयः कथं भवति चेत् तर्हि एवं कुर्मः। अमृतत्वप्राप्ति जगत्कारणत्व व्याप्त इत्यस्य अमृतत्वप्राप्ति उपायतया उपास्यत्वम् इति अन्वयं कुर्मः। भवति वदतु। तत्र व्याप्त इति ससम्बन्धेन सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगुण इत्यस्ति किल। सविशेषणं किल इदम्। तत्र एकत्र विशेषणत्वेन अन्वितस्य व्याप्त अमृतत्वप्राप्त्युपायतया व्याप्तं यद् अमृतत्वप्राप्त्युपायत्वं तेन उपास्यत्वम् इत्यस्ति किल। तत्र उपास्यत्वे अन्वयः कथं भवति? परन्तु भाष्यकारेष्टम् उपास्यत्वे अन्वयः इत्येव। अमृतत्वप्राप्ति उपायतया उपास्यत्वेन श्रुतः अमृतत्व कारणत्वं व्याप्त अथवा एवं स्वीकुर्मः। कारणत्वं व्याप्तम् अमृतत्वप्राप्त्युपायत्वम् अमृतत्वप्राप्त्युपायत्वञ्च उपास्यत्वाभिन्नम् कारणत्वं व्याप्त अमृतत्वप्राप्त्युपायत्वाभिन्न उपास्यत्वेन इति अन्वयः भवति चेत् अमृतत्वप्राप्त्युपायत्वं च उपास्यत्वाभिन्नम् अमृतत्वप्राप्त्युपायत्वाभिन्नं यद् उपास्यत्वम् इत्युच्यते चेत् पूर्वोत्तरवाक्ययोः अन्वयः सम्यक् भवति इत्याशङ्कायाम् अभिधीयते प्राणस्तथानुगमात्। अयम् इन्द्रप्राणशब्दनिर्दिष्टो न जीवमात्रम् अपि तु जीवात् अर्थान्तरभूतं परं ब्रह्म स एष प्राण एव प्रज्ञात्मा आनन्दः अजरः अमृतः इति इन्द्रप्राणशब्दाभ्यां प्रस्तुतस्य आनन्द अजर अमृत शब्दसामानाधिकरण्येन अनुगमः पूर्ववाक्यप्रकृतस्य उत्तरवाक्येन सम्बन्धः अनुगमः। पूर्ववाक्यप्रकृतस्य उत्तरवाक्येन सम्बन्धः अनुगमः इत्युच्यते। अयम् अनुगमः इन्द्रप्राणशब्दाभ्यां प्रस्तुतस्य आनन्द अजर अमृतशब्दसामानाधिकरण्येन अनुगमः सामानाधिकरण्येन अन्वयः। इदानीम् इन्द्रप्राणशब्दः पूर्ववाक्यप्रस्तुतः तस्य उत्तरवाक्येन अन्वयः न वक्तुरात्मोपदेशात् चेत् अध्यात्मसम्बन्धभूमा ह्यस्मिन् इति सूत्रम्। तत्र वदति इन्द्रप्राणशब्दनिर्दिष्टस्य इन्द्रप्राणशब्दनिर्दिष्टस्य आनन्दः अजरः अमृतः इत्यनेन ऐकार्थ्यात् परं ब्रह्म इति भवता उक्तम्। तद् नोपपद्यते तद् नोपपद्यते कुतः? वक्तुः आत्मोपदेशः मामे विजानीहि प्राणोऽस्मि प्रज्ञात्मा तं माम् आयुः अमृतमित्युपास्व। अनन्तरं त्रिशीर्षाणां त्वाष्णम् अहनम्। अत्र पश्यन्तु एतादृशस्थले अस्मत्शब्दः दृश्यते। आहनम् इत्यत्र यद्यपि अस्मत्शब्दः वर्तते सापि उत्तमपुरुषः वर्तते। मामे विजानीहि इत्यत्र अस्मत्शब्दः वर्तते। प्राणोऽस्मि प्रज्ञात्मा तं माम् आयुः अमृतमित्युपास्व इत्यत्र
माम् इति वर्तते इत्येवमादिना त्वाष्ट्रवधादिभिः प्रज्ञातजीवभावस्य त्वाष्ट्रवधादिभिः जीवभावः प्रज्ञातः त्वाष्ट्रवधादिना जीवभावः प्रज्ञातः त्वाष्ट्रवधादिभिः प्रज्ञातजीवभावस्य स्वात्मन एव उपास्यतां प्रदर्शनाय उपदिशति प्रज्ञातजीवभावस्य स्वात्मजीवभावस्य इन्द्रस्य स्वात्मन एव उपास्यतां प्रदर्शनाय उपदिशति अतः उपक्रमे जीवविशेषः इति अवगते सति आनन्दः अजरः अमृतः इत्यादिकं तदनुगुणतया वर्णनीयम् आनन्दत्वं जीवस्वरूपस्य आनन्दत्वं वर्तते अजरत्वं वर्तते नित्यत्वस्वरूपस्य नित्यत्वं वर्तते अमरत्वमपि आपेक्षिकम् अमरत्वं वक्तुं शक्यते इति चेत् उपक्रमे तदेव प्रतिपादयति जीवविशेष इति उपक्रमे अवगतश्चेत् आनन्दः अजरः अमृतः इत्यादिभिः उपसंहारः तदनुगुण एव वर्णनीयः इति परिहरति अध्यात्मसम्बन्धभूमा हि अस्मिन् तत्र अध्यात्मसम्बन्धभूमा इति अर्थद्वयं वर्णितम् प्रथमतः आत्मनि सम्बन्धः अध्यात्मसम्बन्धः द्वितीयम् अध्यात्मम् इत्यस्य आत्मवृत्ति इत्यर्थः अत्र अध्यात्मम् इत्यस्य आत्मसम्बन्धः इत्यर्थः अध्यात्मम् इत्यस्य आत्मसम्बन्धः इत्यर्थः आत्मसम्बन्धस्य भूमा भूयस्त्वं भूमशब्दः भावपरः बह्वादिभ्यः पृथ्वादिभ्यः इमनिष्वा इति सूत्रम् तत्र बहुशब्दः पृथ्वादिगणे पठितः बहोः भूः भवति इमनिच् प्रत्ययः भवति बहोः भू इति आदेशः इमनिच् प्रत्ययः भवति भूमा इति भवति बहुत्वम् तत्र आत्मसम्बन्धानां बहुत्वं वर्तते आत्मनि ये पदार्थाः सम्बध्यमानाः आधेयत्वेन तेषां बहुत्वेन सम्बन्धबहुत्वं भवति सम्बन्धिनां बहुत्वेन सम्बन्धिबहुत्वं वर्तते ज्ञातं वा तत्र न इति पूर्वोक्ताक्षेपः वक्तुः आत्मोपदेशः वक्तुः आत्मत्वेन उपदेशः वर्तते इति चेत् अध्यात्मसम्बन्धभूमा अपि अस्मिन् हि वक्तरी परमात्मन्येव अस्मिन् वक्तरी परमात्मन्येव अध्यात्मसम्बन्धभूमा सम्भवति अध्यात्मसम्बन्धभूमा हि अस्मिन् हि शब्दः अवधारणार्थकः भवति तत्र वक्तरि परमात्मन्येव हि सम्भवति हि शब्दः हेतोऽपि वक्तुं शक्यते हि यतः वक्तरि परमात्मनि सत्येव इदं बहुत्वं सम्भवति तद्यथा रसस्य अरेषु नेमिरर्पिता नामभौ अराः अर्पिताः एवमेव एताः भूतमात्राः प्रज्ञामात्रासु अर्पिताः प्रज्ञामात्राः प्राणे अर्पिताः स एष प्राण एव प्रज्ञात्मा आनन्दः अजरः अमृतः इति वर्तते एवमेव एताः भूतमात्राः प्रज्ञामात्रासु अर्पिताः प्रज्ञामात्राः प्राणे अर्पिताः इति भूतमात्राः प्रज्ञामात्राः इत्यस्ति प्रज्ञामात्रा शब्देन जीवाः उच्यन्ते भूतमात्रा शब्देन अचेतनपदार्थाः सर्वे उक्ताः अचेतनपदार्थाः सर्वेपि चेतन आधारकाः भवन्ति एते चेतनाः सर्वेपि अस्मिन् पदार्थे वर्तन्ते प्राणशब्दाभिधेये वर्तन्ते एवञ्च इन्द्रप्राणशब्दाभिधेयं
वस्तु परमात्मैव इति स एव आनन्दः अजरः अमृतः इति अग्रे अग्रे अन्ते उच्यते इति वक्तव्यम्। अध्यात्मसम्बन्धभूमा आत्मसम्बन्धानां बहुत्वं हि परमात्मनि वक्तरि सत्येव सम्भवति इत्यर्थः। तदेतत् चेतनाचेतनात्मकृत्स्नवत्स्वाधारत्वं जीवादर्थान्तरभूते अस्मिन् परमात्मन्येव उपपद्यते इत्यस्ति पङ्क्तिः। पश्यतु कथम् उक्तम्, भूतमात्राः प्रज्ञामात्रासु अर्पिताः, प्रज्ञामात्राः प्राणे अर्पिताः इति कथने सति प्रज्ञामात्राधारत्वेन लभ्यते, प्रज्ञामात्राधारत्वेन लभ्यते, भूतमात्राधारत्वं तु न लभ्यते। भूतमात्रास्तु प्रज्ञामात्राधारकाः इत्येव किल, परन्तु भाष्यकारैः किं कथितं, तदेतत् चेतनाचेतनात्मककृत्स्नवस्त्वाधारत्वं जीवादर्थान्तरभूते अस्मिन् परमात्मन्येव उपपद्यते। जीवादर्थान्तरभूते अस्मिन् परमात्मन्येव उपपद्यते इत्युक्तिकाले चेतनाचेतन इत्युक्तम्। एवञ्च कुतः एवम् उक्तमिति चेत् परम्परया प्रज्ञामात्राधारत्वं परम्परया भूतमात्राधारत्वम् अत्र अस्ति इति कृत्वा चेतनाचेतने इत्युक्तम्। अत्र योजनायां तद्यथा रथस्य हरेषु नेमिरर्पिता तस्य रथस्य हरेषु तद्यथा रथस्य हरेषु नेमिरर्पिता नाभौ हराः अर्पिताः एवमेव एताः भूतमात्राः प्रज्ञामात्राः अर्पिताः इति एकमेव वाक्यमत्र एकमेव वाक्यम् अत्र प्रमाणतया स्वीकृतम्, एकमेव वाक्यमत्र प्रमाणतया स्वीकृतम्। द्वितीययोजनायां तावत् बहूनि वाक्यानि स्वीक्रियन्ते। अध्यात्म इत्यस्य परमात्मनि विद्यमानाः इत्यर्थः। परमात्मनि विद्यमानाः ये पदार्थाः तेषां बहुत्वं परमात्मा असाधारणधर्मा अस्मिन् अध्यात्मसम्बन्धभूमाख्यस्मिन् परमात्मा असाधारणधर्मा अध्यात्मशब्देन उच्यन्ते। तत्सम्बन्धभूयस्त्वम् अत्र उच्यते, अस्मिन् प्रकरणे उच्यते। त्वमेव मे वरं वृणीष्व यन्त्वं मनुष्याय हिततमं मन्यसे मा उपास्व इति परमात्मा असाधारण मोक्षसाधन उपासनकर्मत्वं प्राणशब्दनिर्दिष्टस्य इन्द्रस्य प्रतीयते। परमात्मा असाधारण मोक्षसाधन उपासनकर्मत्वं परमात्मा असाधारणं मोक्षसाधन उपासनकर्मत्वं। पश्यतु अत्रापि उपास्यत्वेन जगत्कारणत्वं व्याप्यम् इति मन्यते भाष्यकारः। तथा च परमात्मा असाधारण मोक्षसाधन उपासनकर्मत्वं परमात्मा असाधारण मोक्षसाधन उपासनकर्मत्वं प्राणशब्दनिर्दिष्टस्य इन्द्रस्य प्रतीयते। यथा एष एव साधुकर्म कारयति तं यमेभ्यो लोकेभ्यः उन्निनीशति, एष एव असाधुकर्म कारयति तं यमधो निनीशति। सर्वस्य कर्मणः कारयितृत्वं परमात्मधर्मः। अयमेको धर्मः, सर्वस्य कर्मणः कारयितृत्वम् इत्यत्र सर्वशब्देन साधुकर्म असाधुकर्म इति उभयमपि विवक्षितम्। तथा तद्यथा रथस्य हरेषु नेमिरर्पिता नाभावरार्पिताः इति वाक्येन सर्वाधारत्वम् उक्तं वर्तते। सर्वाधारत्वं सर्वकर्मकार्येतृत्वं च भगवदेव धर्मः। तथैव
स एष प्राण एव प्रज्ञात्मा आनन्दः अजरः अमृतः इति एते परमात्मन एव धर्माः आनन्दत्वात् अजरत्वादयः एष लोकाधिपतिः एष सर्वेशः इति परमात्मन्येव सम्भवति एष लोकाधिपतिः इत्यनेन सर्वलोकशेषित्वम् उक्तम् सर्वेशः इत्यनेन सर्वनियन्तृत्वम् उक्तम् तदेवम् अध्यात्मसम्बन्धभूम्नः अत्र विद्यमानत्वात् परमात्मैव अत्र इन्द्रप्राणशब्दनिर्दिष्टः कथं तर्हि प्रज्ञातजीवभावस्य इन्द्रस्य स्वात्मनः उपास्यत्वोपदेशः सङ्गच्छते अयम् इन्द्रः प्रज्ञातजीवभावः प्रज्ञातः जीवभावः यस्य अयम् जीवः अयम् इन्द्रः जीवत्वेन प्रज्ञातः तेन अन्यैश्च तस्य उपास्यत्वोपदेशः कथं सङ्गच्छते चेत् शास्त्रदृष्ट्या उपदेशः वामदेववत् इति सूत्रम् तत्र शास्त्रेण दृष्टिः शास्त्रदृष्टिः इति विग्रहः प्रज्ञातजीवभावेन इन्द्रेण मामेव विजानीहि मामुपास्व इति उपास्यस्य ब्रह्मणः स्वात्मत्वेन उपदेशः अयम् उक्तः उपास्यस्य ब्रह्मणः स्वात्मत्वेन उपदेशोऽयं न प्रमाणान्तरप्राप्त स्वात्म अवलोकनकृतः स्वात्म अवलोकनं नाम यथावस्थित ज्ञानं जीवस्य स्वविषयकं यथावस्थित ज्ञानम् इदं ज्ञानं कथं भवति शास्त्रेण योगः कृतः योगमहिम्ना इदम् अवलोकनं जातम् तदे प्रमाणान्तरप्राप्तं यत् स्वात्म अवलोकनं तत्कृतः अयम् उपदेशः न वामदेवादयः शास्त्रेण ज्ञात्वा योगादिकं विधाय स्वात्मावलोकनं कृतवन्तः तदनन्तरम् उपदेशं कृतवन्तः अपि तु शास्त्रेण स्वात्मदृष्टिः कृतः यदुक्तं भवति अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी ऐतदात्म्यमिदं सर्वम् अन्तःप्रविष्टः शास्त्रजनानां सर्वात्मा शास्त्राणि वदति अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्यस्ति ऐतदात्म्यमिदं सर्वं भगवदात्मकं भवति इति अन्तःप्रविष्टशास्त्राजनानां सर्वात्मा इत्यपि वर्तते या आत्मनिष्ठम् आत्मनोऽन्तरः यमात्मा न वेद यस्यात्मा शरीरं यात्मानमन्तरो यमयति एष सर्वभूतान्तरात्मा अपगतपात्मा दिव्यो देव एको नारायणः इति तत्र एवं शास्त्रेण किं ज्ञातम् अयं परमात्मा जीवशरीरकः इति ज्ञात्वा इति जीवशरीरकः इति ज्ञात्वा एष सर्वभूतान्तरात्मा अपहतपात्मादित्यो देव एको नारायणः इत्येवमादिना शास्त्रेण जीवात्मशरीरकं परमात्मानम् अवगत्य जीवात्मवाचिनाम् अहंत्वमादिशब्दानां परमात्मन्येव पर्यवसानं जानाति शास्त्रेण किम् अवगच्छति शरीरभावम् अवगच्छति तदनन्तरं शरीरवाचकाः शब्दाः शरीरेण पर्यवस्यन्ति इति जानाति मामे विजानाहि मामुपास्व इति स्वात्मशरीरकं परमात्मानमेव उपास्यत्वेन उपदिदेशः सर्वे शब्दाः भगवद्वाचकाः इति जानाति चेत् तदनन्तरं माम् इति उपदेशं करोति
मामे विजानेहि मामुपास्व इति उपदेशं करोति। स्वात्मशरीरकं परमात्मानमेव उपास्यत्वेन उपदिशति। ज्ञातं वा? वामदेववत् इत्यस्ति। यथा वामदेवः परस्य ब्रह्मणः सर्वान्तरात्मत्वं सर्वस्य तच्छरीरत्वं शरीरवाचिनां शब्दानां शरीरीपर्यवसानं च ज्ञात्वा परस्य ब्रह्मणः सर्वान्तर्यामित्वं सर्वान्तर्यामित्वश्रुत्या किं ज्ञायते? सर्वे पदार्थाः भगवस्य शरीरभूताः इति ज्ञायते। अनन्तरं शरीरवाचकाः शब्दाः शरीरपर्यन्त अभिधायिनः इति ज्ञायते। एतत् सर्वं पश्यन् इत्यस्ति किल? अत्र पश्यन् इति तु ज्ञात्वा इत्येव अर्थः। ज्ञात्वा इत्येव अर्थः। पश्य अहं स्वात्मशरीरकम् अहमिति स्वात्मशरीरकं ब्रह्म निर्दिश्य शरीरेण पर्यवसानं पश्यन् इत्यस्ति। तत्र पर्यवसानं पश्यन् इत्यस्ति। अयम् आशयः शब्दानां शरीरेण पर्यवसानं कथं दर्शनविषयः भवितुमर्हति? अन्तर्यामिपर्यन्तं सः अवलोकनं कर्तुं शक्नोति योगमहिम्ना अन्तर्यामिपर्यन्तम् अवलोकनं कर्तुं शक्नोति। परन्तु सर्वेषां शब्दानां शरीरेण पर्यवसानं कथं सः द्रष्टुं शक्नोति? अतः पश्यन् इत्यस्य जानन् इत्येव अर्थः। यतः पूर्वं पर्यवसानं ज्ञात्वा इति उक्तिरस्ति। परमात्मन्ये पर्यवसानं ज्ञात्वा इति अस्ति। अहम् इति स्वात्मशरीरकं परं ब्रह्म निर्दिश्य तत् सामानाधिकरण्येन मनुसूर्यादीन् व्यपदिशति। अहमिति स्वात्मशरीरकं परं ब्रह्म निर्दिश्य तत् सामानाधिकरण्येन मनुसूर्यादीन् व्यपदिशति। तद्धैतत् पश्यन् ऋषिर्वामदेवः प्रतिपेदे अहम् अनुरभवं सूर्यश्च अहं कक्षीवान् ऋषिरस्मि विप्रः इत्यादिना। यथा च प्रह्लादः सर्वगत्वात् अन्तस्य स एवाहम् अवस्थितः मत्तः सर्वमिदं सर्वमहं सर्वं मयि सर्वं सनातने इति। अत्र पश्यतु, सर्वगत्वात् अनन्तस्य अनन्तः सर्वगः स एवाहम् अवस्थितः अहं स एव मत्तः सर्वं भवति अहं सर्वं भवामि मयि सर्वं भवति। सर्वगत्वात् अनन्तस्य स एवाहम् अवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने इत्यादि वदति। अस्मिन् प्रकरणे जीववाच्यभिः शब्दैः अचिद्विशेषाभिधायिभिश्च उपास्यभूतस्य परस्य ब्रह्मणा अभिधाने कारणं चोद्यपूर्वकमाह। अस्मिन् प्रकरणे जीववाचिभिः शब्दैः अचिद्विशेषाभिधायिभिश्च उपास्यभूतस्य परस्य ब्रह्मणा अभिधाने कारणं चोद्यपूर्वकमाह। अस्मिन् प्रकरणे जीववाचिनः ये शब्दाः तैः शब्दैः परमात्मा उच्यते। अचिद्विशेषाभिधायिनः केचित् शब्दाः प्राणादिशब्दाः तैः शब्दैरपि परस्य ब्रह्मणः अभिधानं दृश्यते। तत्र कारणं किम् इति प्रश्नः। जीवमुख्यप्राणलिङ्गा इति प्रश्नः। जीवलिङ्गानि सन्ति, मुख्यप्राणलिङ्गानि सन्ति। मुख्यप्राणशब्देन वायुविशेषः उच्यते। न इति चेत् तत्र अत्र जीवाः एव उच्यन्ते। जीववाचनशब्दाः परमात्मवाचनाः न भवन्ति चेत् न उपासात्रैविध्या इति समाधानम्। न वाचं विजिज्ञासीत। कुत्र जीवमुख्यप्राणलिङ्गानि सन्ति? न वाचं विजिज्ञासीत वक्तारं विद्यात् इति वाक्यमस्ति। वाचः उपासनं न कर्तव्यम्, वक्तुः उपासनं कर्तव्यम् इत्युक्तौ निषेध्यं वाक् निषेध्या भवति वाक् अथवा निषेध्यं वागुपासनं।
वागुपासनानिषेधनपूर्वकं वक्तृपासनं विहितं चेत् तर्हि वाक्सम्बन्धी किल वक्तृशब्देन विवक्षितः वाक्सम्बन्धी परमात्मा न भवति। ऋषीर्षाणं त्वाष्ट्रवहनम् इत्यस्ति। तत्र शीर्षत्रयविशिष्टं त्वाष्ट्रं तुष्टा इति कश्चित् असुरः तुष्टुः पुत्रः त्वाष्ट्रः तम् अहं नाशितवान् इति वदति। अरुन्मुखान् यतीन् सालावृकेभ्यः प्रायच्छम्। प्रणवरहिताः ये यतयः तान् सालावृकसंज्ञकेभ्यः शुनकेभ्यः दत्तवान् इति अर्थः। अरुन्मुखान् इत्यस्य व्याख्यानम् एवं वर्तते। अस्तु, इदं कार्यं केन कृतं? जीवेन कृतं, जीवविशेषेण इन्द्रेण कृतं। यावद्यस्मिन् शरीरे प्राणो वसति तावद् आयुः, यावदस्मिन् शरीरे प्राणो वसति तावत्पर्यन्तं आयुः इत्यत्र प्राणशब्देन वायुविशेष एव गृहीतः। अथ खलु प्राण एव प्रज्ञात्मा इदं शरीरं प्रैरिति उत्थापयति। अथ खलु प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्य उत्थापयति। प्राण एव प्रज्ञात्मा इदं सर्वं परिगृह्य उत्थापयति। प्राणः प्रज्ञात्मा इदं सर्वं परिगृह्य उत्थापयति। तत्र प्राणशब्दः अचेतनपरः। इदं शरीरं परिगृह्य उत्थापयति इत्युक्तौ वायुविशेषः किल तत्कार्यं करोति इति मुख्यप्राणलिङ्गाच्च न अध्यात्मसम्बन्धभूमा। पूर्वपक्षिमते प्रज्ञात्मा इत्यस्य कथमन्वयः? प्रज्ञात्मा इत्यत्र प्रज्ञशब्देन जीवः उच्यते। जीवस्य आत्मानः जीवस्य मुख्यभूतः, जीवस्य अत्यन्तम् आवश्यकः इत्यर्थः। एवञ्च मुख्यप्राणः जीवविशेषश्च प्रज्ञः प्राज्ञः इति प्रयोगः वर्तते। ज्ञः इति जीवे प्रयोक्तुं शक्यते। प्रज्ञः तस्य आत्मानं तस्य अत्यन्तम् अपेक्षितः, तस्य असाधारणधर्मः प्राणरूपः। न उपासनात्रैविध्यात्, उपासनत्रैविध्यम् उपदेष्टुं तत्तच्छब्देन अभिधानम्। उपासनत्रैविध्यम् उपदेष्टुं तत्तच्छब्देन अभिधानं वर्तते। किम् उपासनत्रैविध्यम् इति चेत् निखिलकारणभूतस्य ब्रह्मणः स्वरूपेण अनुसन्धानम् एकम्, भोक्तृवर्गशरीरकत्व अनुसन्धानम् अपरम्, भोग्य भोगोपकरण शरीरकत्व अनुसन्धानमिति त्रिविधमनुसन्धानम् उपदेष्टुमित्यर्थः। तत्र स्वरूपेण अनुसन्धानं, भोक्तृवर्गशरीरकत्व अनुसन्धानं, भोग्य भोगोपकरण शरीरकत्व अनुसन्धानमिति त्रिविधमनुसन्धानम् अत्र उक्तम्। त्रिविधं ब्रह्मानुसन्धानं प्रकरणान्तरेष्वपि आश्रितम्। त्रिविधं ब्रह्मानुसन्धानं प्रकरणान्तरेष्वपि आश्रितं वर्तते। कुत्र? सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र स्वरूपेण अनुसन्धानम्, आनन्दो ब्रह्म इत्यत्र स्वरूपेण अनुसन्धानम्। तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य तच्चत्यच्चाभवत्। सत् त्यत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विज्ञानञ्च विज्ञानञ्च सत्यञ्च ऋतञ्च सत्यमभवत् इत्युक्तम्। तत्र भोक्तृशरीरतया भोग्य भोग उपकरण शरीरतया च अनुसन्धानम्। तत्र पश्यतु, सत् त्यत् तत्शब्देन भोक्तृवर्गः उच्यते। त्यत् शब्देन भोग्य भोगोपकरणादिकम् अचेतनम् उच्यते। निरुक्तञ्च निरुक्तञ्च निलयनञ्च अनिलयनञ्च आधारत्वं निलयनशब्देन उच्यते। विज्ञानञ्च अविज्ञानञ्च सत्यञ्च अनृतञ्च। तत्र सत्यञ्च अनृतञ्च इत्यनेन चिद्व्यष्टिः अचिद्व्यष्टिश्च उच्यते इति पूर्वमेव उक्तम्।
सर्वं सत्यमभवत् एतत् सर्वमपि एतद्रूपेण किम् अभवत् ब्रह्मैव अभवत् इत्युक्तम्। एवञ्च भोक्तृशरीरकतया भोगोपकरणशरीरकतया च अनुसन्धानं तत्रैव वर्तते। इहापि तद् त्रिविध अनुसन्धानं विद्यते एव। उपासात्रैविध्यात् उपासात्रैविध्यम् उपदेष्टुमित्यर्थः। उपासात्रैविध्यात् उपासात्रैविध्यम् उपदेष्टुम् इत्यर्थः। आश्रितत्वादि इदम् उपासात्रैविध्यम् प्रकरणान्तरेष्वपि आश्रितम्। इह तद्योगादित्यस्ति। अत्र तद्योगः वर्तते त्रिविधमनुसन्धानम् अत्रापि युज्यते इति। त्रिविधमनुसन्धानम् अत्रापि युज्यते। अनेन किम् आयातम्? इन्द्रशब्देन इन्द्रशरीरकः परमात्मा उच्यते। इन्द्रशरीरकत्वेन परमात्मोपासनम् अत्र विवक्षितम्। प्राणलिङ्गानि सन्ति वा? तर्हि प्राणशरीरकत्वेन भगवदुपासनम् अत्र विवक्षितम्। एतदेव अत्रापि त्रिविधमुपासनं वक्तुं शक्यते। यत्र तावत् ब्रह्मण एव निर्देशः वर्तते अत्र तत्र स्वरूपेण उपासनापि स्वीकर्तुं शक्यते इति। आनन्दः अजरः अमृतः इत्यत्र स्वरूपेण अनुसन्धानं। प्राणोऽस्मि इत्यादौ अचिद्विशिष्ट अनुसन्धानं। मामुपास्व इत्यत्र चिद्विशिष्ट अनुसन्धानम् इति स्थितिः। एतदुक्तं भवति यत्र हिरण्यगर्भादिजीवविशेषाणां प्रकृत्याद्यचेतन-अचेतनविशेषाणां च परमात्मा-असाधारणधर्मयोगः तदभिधायिनां शब्दानां परमात्मवाच्यशब्दैः सामानाधिकरण्यं वादिष्यते। तत्र परमात्मनः तत् चित् विशेषान्तर-आत्मत्वानुसन्धानं प्रतिविपादयितमिति। पश्यतु, हिरण्यगर्भादिजीवविशेषाणां यत्र हिरण्यगर्भादिजीवविशेषाणां प्रकृत्यादि अचेतनविशेषाणां परमात्मा असाधारणधर्मयोगः वर्तते। हिरण्यगर्भादिजीवविशेषाणां प्रकृत्यादि अचेतनविशेषाणां च परमात्मा असाधारणधर्मयोगः वर्तते। तत्र तदभिधायिनां शब्दानां चेतन अचेतन अभिधायिनां शब्दानां परमात्मवाच्यशब्दैः सामानाधिकरण्यं वा दृश्यते। तद्वा भवति तत्र परमात्मनः विशिष्टत्वेन अनुसन्धानम् इष्टम्। सम्यक् पश्यतु, परविद्यासु जीवोक्तिः निरुक्त्यादेः पराश्रया तल्लिङ्ग अन्यथा सिद्धौ तद्विशिष्टावलम्बिनी इति आचार्यस्य सूक्तिः। अत्र पश्यतु, हिरण्यगर्भादिजीवविशेषाणां प्रकृत्यादि अचेतनविशेषाणां परमात्मा असाधारणधर्मयोगः वर्तते। नाम परमात्मा असाधारणधर्मयोगः वर्तते। तर्हि परमात्मा असाधारणधर्मयोगः वर्तते अथवा परमात्मवाच्यशब्द सामानाधिकरण्यं वा वर्तते। उभयत्रापि विशिष्टानुसन्धानं भवति। एकम् उदाहरणम् उच्यते, मामुपास्व इति वर्तते। तत्र परमात्मा असाधारणधर्मैः योगः वर्तते। परमात्मा असाधारणधर्मैः योगः वर्तते। कुत्रचित् परमात्मवाच्यशब्दैः जीवादिवाचकशब्दानां सामानाधिकरण्यं वर्तते। इंद्रो ब्रह्म स ब्रह्मा स शिवस्येन्द्रस्तोक्षरः परमस्वराट्। स ब्रह्मा स शिवस्येन्द्रः सोक्षर परमस्वराट्। तत्र कोऽर्थः? ब्रह्मशरीरकः
शिवशरीरकः परमात्मा इत्यर्थः। तदभिधायिनां शब्दानां परमात्मवाचि शब्दैः सामानाधिकरण्यं वा दृश्यते। तत्र परमात्मनः तत्तच्चित् विशेषान्तर आत्मत्व अनुसन्धानं प्रतिपादितम् इति। अत्र शुकप्रकाशिका वर्तते परमात्मा असाधारण धर्मयोगात् तद्वाचि शब्द सामानाधिकरण्याच्च विशिष्टोपासनपरत्वम् अवगम्यते इति। अतः इन्द्रप्राणशब्दनिर्दिष्टः जीवात् अर्थान्तरभूतः परमात्मैवेति सिद्धम्। अत्र कश्चित् प्रश्नः क्रियते उपक्रमे हि जीवलिङ्गानि सन्ति तत्र अन्ते ब्रह्मलिङ्गानि सन्ति इति किल उक्तम्। उपक्रमस्य प्राबल्यं किल इष्यते पूर्णमीमांसाशास्त्रे। तर्हि कथम् एवम् चेत् अवयवयोर्विरोधे सति उपक्रमस्य प्राबल्यम्। अवयवस्य अवयविना विरोधः यत्र भवति तत्र महावाक्यभूतम् अवयवी आश्रयणीयम् इति सिद्धान्तः। अयं विषयः शुकप्रकाशिकायाम् उक्तः वर्तते। शुकप्रकाशिकायामेव उच्यते अयं विषयः दृष्टः। अत्र पश्यन्तु उपसंहारवाक्यम् उपक्रमबाधितमिति पूर्वपक्षिणा उक्तम्। तत्र इदम् उत्तरम् उक्तं भवति। उपक्रम उपसंहारो वाक्य अवयवो तयोः अवयवभूतयोः परस्परविरोधे उपक्रम प्राबल्यम् न तु अवयवविरोधे। अत्र तु अनेक अवान्तरवाक्यैः पर्यालोचितैः प्रतिपन्नस्य महावाक्यार्थस्य वाक्यार्थस्य अवयविन विरोधः अवयवभूत उपक्रम दुर्बलः विरोधे अवयवभूत उपक्रमः दुर्बलः। यथा गंगायां घोषः प्रतिवसति इत्यादौ घोषः प्रतिवसति इति पदाभ्यां प्रतिपन्न वाक्यार्थम् उपक्रमश्च गंगापदं न बाधते। प्रतिपन्नं वाक्यार्थं प्रति उपक्रमश्च गंगापदं न बाधकम् अपि तु स्वयं तदनुगुणार्थ एव भवति। स्वयं तदनुगुणार्थमेव भवति इति पाठस्य स्वयं तदनुगुणार्थमेव भवति तद्वदिति ज्ञायते वा। अतः अस्मिन् अधिकरणे शुद्धः सा न्यायः भवति।